बोधम् शेषाचले सुचिरभूरित छात्रवृन्दं शेषाद्रिनाथ गुरुवर्यमहं प्रपद्ये। एतावता नवमाध्याये पञ्चश्लोकाः पठिताः। इदानीं षष्ठः श्लोकः पठ्यते। सर्वस्य अस्य संकल्पायत्तस्थितिप्रवृत्तित्वे निदर्शनमाह। पूर्वं किमुक्तं पञ्चमश्लोके मत्स्थानि सर्वभूतानि इति प्रतिपादितमासीत्। मत्स्थानि सर्वभूतानि इति न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थः ममात्मा भूतभावनः इति उक्तम्। मत्स्थानि सर्वभूतानि न चाहं तेषु अवस्थितः इति प्रतिपादितमासीत् भगवता। अनेन किं ज्ञायते? सर्वमपि तस्य संकल्पेन एव खलु लोके जायते इति प्रतिपादितमासीत्। इदानीं सन्देहः उदेति सर्वस्य अस्य स्वसंकल्पायत्तस्थितिप्रवृत्तित्वे निदर्शनमाह। अर्जुनः अमुं विषयं पृच्छति। एवं मनसि चिन्त्यताम्। इदानीं स्वीय संकल्पायत्तप्रवृत्तित्वेन कोरचिगो स्वीय संकल्पायत्त प्रवृत्तित्वेन सर्वमपि तिष्ठन्ति। सर्वेष्वपि पदार्थेषु अस्य प्रवृत्तिरस्ति। एवमेव सर्वाण्यपि वस्तूनि अस्य संकल्पाधीनानि। अनेन अधीनेनैव सर्वं वस्तु तिष्ठति इति कथने एकस्य परब्रह्मणः सर्वेष्वपि पदार्थेषु प्रवृत्तित्वं स्थितित्वं कथं संभवति? सर्वान्तरात्मत्वम् अस्य संभवति वा इति जिज्ञासायाम् अर्जुनः अमुं प्रश्नं पृच्छति। तदर्थं भगवता अयं श्लोकः उच्यते। यथाकाशस्थितो नित्यं वायुः सर्वत्र घोमहान् तथा सर्वाणि भूतानि मत्स्थानि इत्युपधारय। इदानीं सर्वत्र ग, सर्वत्र गच्छति इति सर्वत्र ग, सर्वत्र गः, सर्वत्रापि अस्य सञ्चरणमस्ति। अचेतनपदार्थेषु एवं चेतनपदार्थेषु च अस्य सञ्चरणं तावत् वर्तते। श्रुतिः वदति खलु अन्तर्बहिश्च तत्सर्वम् इति वदति खलु। अतः सर्वत्र सञ्चरणम् अस्ति इति हेतोः अयं महान् भवति, महान् भवति। अतएव यथाकाशस्थितो नित्यं वायुः सर्वत्र घोमहान् इति। एवमेव नित्यम् आकाशे स्थितः। इदानीम् आकाशे सर्वत्रापि तिष्ठति अयं वायुः। इदानीं वायुः आकाशे तिष्ठति, परम् अहं धारकः अस्मि तस्य। वायोः धारकत्वं कस्य संभवति? भगवतः संभवति, न तु आकाशस्य। सामान्यतः यदि वयं पश्यामः किं भवति? सामान्यतया यदि अस्माभिः दृश्यते चेत् वायुः
आकाशात् समुत्पन्नः पदार्थः इति ज्ञायते। आकाशात् वायुः इति उक्तत्वात् आकाशात् अयं वायुपदार्थः समुत्पन्नः इति ज्ञायते। वस्तुतः वायोः उत्पत्तिः कुतः जाता? परमात्मनः वायोः उत्पत्तिः जाता वर्तते। अतः वायुः नित्यम् आकाशे स्थितः वायुः यथा मामेव धारकत्वेन नियन्तृत्वेन स्वीकरोति तथा एवमेव सर्वाण्यपि भूतानि वर्तानि इत्युपधारय। लोके वायुः दृष्टान्तः। वायोः दृष्टान्तेन अयं विषयः अस्माभिः स्पष्टं ज्ञातव्यः। यथा वायुः वायोः धारकत्वेन नियन्तृत्वेन भगवान् अस्ति तथैव सर्वस्यापि वस्तुनः धारकत्वेन नियन्तृत्वेन च भगवान् वर्तते इति उपधारय ज्ञायतां जानातु इत्युच्यते। इदानीं भाष्यकारस्य पंक्तिः एवमस्ति यथा आकाशे अनालम्बने महान् वायुः स्थितः सर्वत्र गच्छति एवम् अर्थः वक्तव्यः। इदानीं वायोः सम्बन्धः अस्ति। इदानीं वायोः सम्बन्धः आकाशस्य वर्तते, परम् अस्माभिः द्रष्टुं न शक्यते। वायुः अस्ति, इदानीम् आकाशः शून्यप्रदेशः। शून्यप्रदेशे आकाशे वायुः अस्ति। आकाश सहायेन खलु वायुः सर्वत्र गच्छति, परम् आकाशवायोः सम्बन्धः बहिः न दृश्यते। तद्वत् यथा वायुः आकाशे सर्वत्र गच्छति तथैव सर्वत्र गः अहं सर्वत्रापि संचरितः अहं सर्वाण्यपि सर्वेषु अपि भूतेषु नियंत्रित्वेन धारकत्वेन अहम् अस्मि। यथा आकाशे अनालंबने महान् वायुः स्थितः आधारः नास्ति, आकाशः शून्यप्रदेशः, तत्र तावत् आधारः नास्त्येव वायोः, तथापि वायुः तत्र तिष्ठति खलु। तद्वत् स तु वायुः निरालम्बनः मदायत्त स्थितिः इति अवश्यम् अभ्युपगमनीयः। आलम्बनं नास्ति इति न, तत्रापि आलम्बनम् अस्ति। कः आलम्बनत्वेन कः वर्तते? आलम्बनत्वेन अहमस्मि। मदायत्त स्थितिः वर्तते तत्र। मत्सङ्कल्पेनैव वायुः तत्र तिष्ठति, वायुः कार्यं करोति। अहमेव सर्वस्यापि पदार्थस्य कारणभूतः अस्मि इति कारणात् अहं तत्र तिष्ठामि, मयैव धृतः इति विज्ञायते। आकाशः वायुः न आकाशः वायुं न धरति, परं मया ध्रियते, मया ध्रियते। वायुः आकाशेन न धृतः, मया धृतः वायुः इति स्पष्टं प्रतिपाद्यते भगवान्। यथा आकाशे वायोः स्थितिर्वर्तते, मदायत्त स्थितित्वेन संकल्पायत्तेन तस्य स्थितिः वर्तते, तथैव स एवमेव सर्वाण्यपि भूतानि तैः अदृष्टे मयि स्थितानि मयैव धृतानि इत्युपधारय। तैः अदृष्टे
अदृष्टभूतः विषयः दृष्टिगोचरं नास्ति इत्यर्थः। मम पितुः मां धरति, दृष्टिगोचरम् अस्ति तत्र, परं भगवान् सर्वाण्यपि वस्तूनि धरन्ति, सर्वत्रापि भगवान् व्याप्य तिष्ठति। मयि स्थितानि इत्युक्तौ मयि भगवती स्थितान् वर्तन्ते, मयैव धृतानि, सर्वाण्यपि भूतानि मयैव धृतानि इति। यताहुः वेदविदः मेघोदयः सागरसन्निवृत्तिः इन्दोः विभागः स्फुरितानि वायोः विद्युद्विभङ्गः गतिः उष्णः अश्मेः विष्णोः विचित्राः भवन्ति इति। अत्र अयं श्लोकः उद्धृतः वर्तते। मेघः अस्ति, इदानीं मेघः जायते आकाशे, तत्तावत् मेघः कथं जायते? समुद्रात् जलं स्वीकृत्य मेघः नीलवर्णीयः मेघः वर्षं वर्षति, जलं वर्षति। कुत्र वर्षति? समुद्रे वर्षति। समुद्रः तीरं तीर्त्वा गच्छति वा? तथैव तिष्ठति। एवमेव चन्द्रस्य वृद्धिह्रासः जायते। अमावासा आरभ्य पौर्णमी पर्यन्तं वृद्धिः, पौर्णमी आरभ्य अमावास्या पर्यन्तं ह्रासः, एवमेव वृद्धिह्रासः जायते। वायुः वाति, एवमेव विद्युत् ज्वलति। सूर्यस्य सञ्चारः अस्ति, प्रातःकाले अस्यां दिशि उदेति, सायंकाले अस्यां दिशि अस्तं गच्छति इति। इमे कार्यक्रमाः भगवतः संकल्पेनैव खलु जायन्ते लोके। तदेव अनेन श्लोकेन उच्यते, मेघोदयः सागरसन्निवृत्तिः इन्दोः विभागः नाम चन्द्रस्य वृद्धिह्रासः। स्फुरितानि वायुः वाति खलु, ब्रीज इति उच्यते, थंडरस्टॉर्म इति उच्यते, मानसून इति व्यवहारः, स्ट्रार्म इति व्यवहारः अस्ति खलु। मानसून इति उच्यते, अस्ति खलु वायोः विभागः। एवं स्फुरितानि वायोः, विद्युत् विभङ्गः, विद्युत् ज्वलति खलु। गतिः उष्णः अश्मेः, सूर्यस्य गतिः उष्णः अस्ति। பேசு பரவாயில்ல பேசு அப்புறமா विष्णोः विचित्राः प्रभवन्ति। मम मातुः किमपि पृष्टवती आसीत्, दसरा खलु, तदर्थं पीनट् उपयुज्य किमपि कृतमस्ति, अपेक्षते वा इति पृच्छति। मम गृहे अस्मि अधुना, अतः पृच्छन्ति। मधुरान्तके नास्मि, मम गृहे अस्मि। विष्णोः विचित्राः प्रभवन्ति, विष्णोः विचित्राः प्रभवन्ति मायाः। विष्णु माया शब्दस्य संकल्पः इत्यर्थः। विष्णोः संकल्पेन अयं कार्यक्रमः प्रतिदिनं प्रभवति इत्यर्थः। विष्णोः अनन्यसाधारणानि महाश्चर्याणि इत्यर्थः।
महाश्चर्यानि कार्यक्रमाणि महाश्चर्यानि कार्याणि विष्णोः अनन्यसाधारणानि इत्यर्थः। आश्चर्यकराणि भवन्ति। श्रुतिरपि वदति अमुं विषयम् एतस्य वा अक्षरस्य प्रशासने गार्गी सूर्या चन्द्रमसौ विधृतौ तिष्ठतः। एतस्य वा अक्षरस्य प्रशासने, अक्षरशब्दस्य परमात्मा इत्यर्थः। एतस्य वा अक्षरस्य परमात्मनः प्रशासने गार्गी इति तम् आहूय वदन्ति। सूर्या चन्द्रमसौ विधृतौ तिष्ठतः। सूर्यः चन्द्रः उभावपि तिष्ठतः। केषां प्रशासने तिष्ठतः? कस्य प्रशासने तिष्ठतः? अक्षरशब्दवाच्यस्य परमात्मनः प्रशासने तिष्ठतः। बीशास्माद्वातः पवते बीशोदेति सूर्यः। एवमस्ति वेदवाक्यं। बीशास्माद्वातः पवते, तस्य संकल्पेन पवनः वातः पवते। वायुः वाति। उदेति सूर्यः। अग्निः इन्द्रः तेषां कार्याणि कथं कुर्वन्ति? भगवतः संकल्पेन कुर्वन्ति इत्यादिका इति सर्वमपि तस्य संकल्पायत्तः, परमात्मनः संकल्पायत्तः इत्येव उच्यते अनेन षष्ठश्लोकेन। पुनः सप्तमश्लोके अवतारिकां प्रदर्शयति भगवान् भाष्यकारः। सकलेतर निरपेक्षस्य भगवतः संकल्पात् सर्वेषां स्थितिप्रवृत्तिः च उक्ता। तथा तत्संकल्पादेव सर्वेषाम् उत्पत्ति प्रलयौ अपि इत्याह। इदानीं भगवानेव सृष्टिकर्ता स्थितिकर्ता प्रलयकर्ता इत्यस्ति। इदानीं स्थितिविषये उक्तः, सृष्टिविषये कश्चन विषयः प्रतिपादितः षष्ठश्लोके। इदानीं सृष्टिविषये प्रलयविषये उच्यते सप्तमश्लोके। सकलेतर निरपेक्षस्य भगवतः संकल्पात् सर्वेषां प्रवृत्तिश्च उक्ता। अन्यस्य अपेक्षा नास्ति। एकस्य वस्तुनः स्थितेः प्रवृत्तौ च अन्यस्य अपेक्षा नास्ति भगवतः। एवमेव तत्संकल्पादेव सृष्टिः, तत्संकल्पादेव प्रलयः। अनेन किं ज्ञायते? सृष्टिस्थितिप्रलयं त्रयमपि कार्यं भगवतः संकल्पाधीनम् अस्ति इति ज्ञायते। सर्वभूतानि कौन्तेय प्रकृति यान्ति मामिकां, कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। सर्वभूतानि कौन्तेय प्रकृति यान्ति मामिकां, कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। कौन्तेय कुन्तीपुत्र कल्पक्षये सर्वभूतानि मामिकां प्रकृतिं यान्ति। कल्पक्षये चतुर्मुख ब्रह्मणः यथा प्रलयं भवति तथा इत्यर्थः। बहुविधानि प्रलयानि सन्ति, वेदेपि कथितानि वर्तन्ते। अवान्तर प्रलयः इत्यस्ति, सामान्य प्रलयः, अवान्तर प्रलयः, एवं कल्पक्षये कल्पप्रलयः इत्युक्तौ महाप्रलयः। चतुर्मुख ब्रह्मणः आयुः यदा समाप्यते तदानीं कल्पक्षयः। कल्पक्षये सर्वभूतानि मामिकां प्रकृतिं यान्ति। इदानीं सूक्ष्मावस्थां प्राप्नुवन्ति इत्यर्थः। ब्रह्मात्मक प्रकृतिं यान्ति इत्यर्थः। परमात्मा आत्मा अस्ति, प्रकृतिः शरीरमस्ति।
अतः मूल प्रकृतिं प्राप्नुवन्ति सर्वाण्यपि भूतानि तानि अहं कल्पादौ पुनः विसृजामि सूक्ष्म अवस्थां प्राप्य भगवतः सह तिष्ठन्ति सर्वाण्यपि भूतानि कल्पक्षये तदेव प्रलयकालः इत्युच्यते कल्पादौ च तानि वस्तूनि पुनः भगवता सृज्यन्ते तदेव सृष्टिकालः इत्युच्यते पश्यन्तु स्थावर जंगमात्मकानि सर्वाण्यपि भूतानि स्थावर जंगमात्मकानि इत्युक्तौ लिविंग थिंग्स नॉन लिविंग थिंग्स सर्वाणि भूतानि मामिकां मत्शरीरभूतां प्रकृतिं तमः शब्दवाच्यां तमः परो एकीभवति इति अस्ति श्रुतिवाक्यं तमः परे एकीभवति इति तमः शब्दवाच्यां नामरूप विभाग अनर्घां कल्पक्षये कल्पक्षये नाम चतुर्मुख अवसान समये मत्संकल्पाद्यन्ते मत्संकल्पात् चतुर्मुख अवसान समये चतुर्मुखस्य कालः यथा समाप्यते तथा तदा मत्संकल्पात् यान्ति मां सर्वाणि भूतानि मामेव यान्ति तान्येव भूतानि कल्पादौ पुनः विसृजाम्यहम् यथा मनुः अमुं विषयं मनुः सम्यक् वदति आसीदितं तमो भूतं सोभिद्याय शरीरात् स्वात् इति अस्ति इदं वाक्यं तावत् श्रीभाष्ये द्वितीयाध्याये प्रथमपादे स्मृत्यधिकरणे स्पष्टम् उद्धृतमस्ति भगवता भाष्यकारेण यथा मनुः इति तत्रैव लिखितमस्ति आसीदितं तमो भूतम् अप्रज्ञातमलक्षणम् अप्रतर्क्यम् अविज्ञेयम् प्रसुप्तमिव सर्वतः ततः स्वयंभू भगवान् अव्यक्तो व्यञ्जयन्गितम् सोभिद्याय शरीरात् स्वात् शिश्रुक्षुर्विविधा प्रजाः इति सृष्टिक्रमः तत्र उक्तः वर्तते श्रुतिरपि यस्य अव्यक्तं शरीरं सर्वाण्यपि वस्तूनि सूक्ष्म अवस्थां प्राप्य भगवतः शरीरत्वेन मूल प्रकृतौ तिष्ठन्ति खलु अव्यक्तम् अक्षरे लीयते अक्षरं तमसि लीयते तमः परे एकीभवति तम आसीत् तमसा गूढमग्रे प्रकेतम् इत्यादि इत्यादीनि प्रमाणवाक्यानि अत्र उद्धृतानि वर्तन्ते इति सप्तमश्लोकः अत्र प्रतिपादितः प्रकृतिं स्वामवर्तव्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् इति अष्टमश्लोकः स्वां प्रकृतिम् अवष्टभ्य प्रकृतिः परिणामभूता वर्तते मूल प्रकृतिः अवष्टभ्य इदानीम् अष्टौ विधत्वेन परिणामं प्राप्नोति मूल प्रकृतिः इमं कृत्स्नं भूतग्रामम् एते सर्वेपि जीवराशयः प्रकृतेः वशात् मूल प्रकृतेः वशीभूतत्वात् स्वीय अवशं स्वीय वशाभावात् पुनः पुनः विसृजामि पुनः पुनः अहम् एतेषां सृष्टिं करोमि अहम् स्वकीयां विचित्रपरिणामिनीं प्रकृतिम् अवष्टभ्य अष्टधा प्रकृतिः उच्यते अत्र परिणमय्य पूर्वमेव प्रतिपादितमासीत् अष्टधा अष्टरूपा प्रकृतिः इति भूमिर अपो अनलो वायुः इति सप्तमाध्याये अयं विषयः प्रतिपादितः अष्टधा प्रकृतिः इति परिणमय्य इमं चतुर्विधा के भवन्ति देवतिर्यं मनुष्य स्थावरात्मकं भूतग्रामं मदीयायाः मोहिन्याः
गुणमय्याः प्रकृतेः वशात् अवशं स्वीय वशं त्यक्त्वा प्रकृतेः वशं प्राप्नुवन्ति इमे पदार्थाः। अतः पुनः पुनः काले काले विसृजामि, पुनः पुनः एतेषां सृष्टिम् अहं करोमि इत्यर्थः। इति अनेन अद्य अलमस्ति। श्वः सोमवासरे पश्यामः। मंडे इवनिंग 6:15 पश्यामः। धन्यवादः। धन्यवादः एवं।